नगर से भारतदेशम् आगन्तुं विमानयानेन 8 घण्टाः भवति वा? स्विट्जर्लैंड से 8 घण्टाः। अहं स्विट्जर्लैंड आगतवती। दिल्ली नगरतः हेल्सिंकी पर्यन्तं 8 घण्टे 8 घण्टे घण्टाः घटी అంటే గడియారం घण्टाः अतः विमानयानः एकं घण्टाः। अच्छा, ओके। दुबई नगरं न आवश्यकं। दुबई नगरं गन्तुं नावश्यकं। दुबई नगरे तः 18 घण्टाः। 18? बेंगलुरु नगरतः दुबई नगर हेल्सिंकी नगर पर्यन्तं 18 అంటే 18. 8 అంటే 8. आम् डिस्टेंस दूरं भवति। अस्तु। सर्वेभ्यः नमस्कारः। नमस्कारः। भवतः मातापितरः कदा वसति भारतदेशे अपि? मातापितरः विजयनगर नगरे निवसन्ति। विजयनगरं मीन्स विशाखापट्टनम के पास? विजयवाड़ा। ओके। महोदय स्वः సంభాషణ శిబిరస్య ఏమంటారు దాన్ని సెలబ్రేషన్ अस्ति खलु। अस्तु। संभाषण श्वः अहं भवतः मिलति संभाषण शिबिरे चिनोति। वोटिंग अहं कृतवती टिक् कृतवती। आम् इति उत्तरं दत्तवती। जस्ट नो अद्य इప్పుడే वोटिंग या प्रवीण महोदय कृतवान्? अहं न इति प्रेषयति। कृतवान्। भवन्तः अपि कृतवान् खलु महोदय, प्रवीण महोदय? अहं दृष्टवती वोटिंग। आम् वोटिंग अहं श्वः शिबिरे वोटिंग कृतवान्। उत्सवार्थं भवतः अङ्गीकृतवान् खलु? आम् शुक्रवासरः रात्रे जागरण अस्ति। शनिवारः प्रातःकाले समूह इष्टागोष्ठी समूह नास्ति। शनिवारे नास्ति न? शनिवारे नास्ति। आदिवारः रविवारः अस्ति। प्रति रविवारः अस्ति।
उमादेवी महोदये अङ्गीकृतवती वा 10 दिनशिबिरस्य सांस्कृतिक ఏమంటారు సెలబ్రేషన్ ఏమంటారు उत्सव कृते उत्सवार्थम् अङ्गीकृतवान् वा अङ्गीकृतवती न अङ्गीकृतवती म्यूट् मध्ये अस्ति अङ्गीकृतवती अस्तु लक्ष्मी महोदये भवतः शिवरात्रे भवती शिवरात्रे कार्यक्रमः किम्? शिवरात्रि दिवसे मम गृहे अभिषेकम् अस्ति मम पति महोदयः अभिषेकं करिष्यति मम गृहे अपि अभिषेकं मम जनकः एवनानि कृतवान् मम जनकः करिष्यामि वः खलु करिष्यति अहं प्रातःकाले योगाभ्यास करिष्यामि मम मम परिवारः अभिषेकं करिष्यामि शिवरात्रि रात्रे बहु शक्ति उत्पन्नयति परस्वः रात्रे ध्यानं करिष्यामि ध्यानं करिष्यामि करिष्यामि करेक्ट् प्रातः ध्यानं कृत्वा प्रातःकाले शनिवासरः अभिषेकं करिष्यामि सम्यक् उक्तवान् प्रवीण महोदय नवदिवसे भवतः ज्ञानं सम्यक् अधिकः भवति सम्यक् वदतु महोदय अहं रात्रे निद्राकाले पठितवती स्मरणं कृतवान् करोति परीक्षा समये अस्माकमपि तथा एव भवति शारदा महोदय भवती किं नगरे निवसति विशाखपट्टणनगरे निवसामि विशाखपट्टणे हैदराबाद् इति चिन्तयामि न आन्लैन् परीक्षा कृतवती कृतवती हैदराबाद् नगरतः आन्लैन् न कृतवान् अहं नौकानिर्माण प्रथम वैद्याधिकारिणी आसम् निवृत्त उद्योगिनी अहं मम वयसः 67 शारदा महोदये भवती वैद्यरङ्गे किं विभागः स्पेशलैजेशन् नौकानिर्माणे अहं कृतवती न तदा
let me say. तथैव अहं एतद् पीडियाट्रिक्स् डिप्लोमा कृतवती कम्पनीतः MBBS अधिक कम्पनीतः एतद् मर्चिपोतुन्नानु डिप्लोमा कृतवती इंडस्ट्रियल डिप्लोमा पारिश्रामिक डिप्लोमा कृतवती डिप्लोमायां इंडस्ट्रियल उद्योगिनः कथं दर्शितुं accidents भवति administration side what to do किं करवामि like that administration side अहं instrumentation अस्तु labor act like that अहं द्विसहस्रं नौकायान शत्रुघ्ने कार्यकर्ती नौकायान शत्रुघ्ने అంటే ఇండియన్ నావల్ మిసైల్స్ अच्छा अच्छा ओके डिफेंस साइड रक्षण विभागे रक्षण विभागे कार्यकर्ता अस्तु अस्मि आसम पूर्वतः कदा आसम उत्तमं महोदय नौकायानं कृतवान् भवान् नौकायानं कृतवान् नौकायानं अत्र नार्वे देश नौकायानं अस्मान् नौकायानं कृतवान् अहं विशाखपट्टणंतः काकिनाड पर्यन्तं कृतवती प्रथमतः नौका निर्माण पुरतः ट्रायल लो एम्प्लॉयीस् गेनी आरोग्य समस्या भवति वयं रक्षणार्थम् आरोग्य रक्षणार्थम् अहमपि गतवती उत्तमं महोदय भवती महोदय भवती पचितवान् महोदय कानि व्यञ्जनानि पचितवान् भवती मम कृते भवती नास्ति महोदय अत्र ग्रामः गच्छामि न पचितवती माता पचितवती मम स्नुषा पचितवती उपहारः अहं पचितवती सर्वेभ्यो नमस्कारः महोदय नमस्कारः प्रभातम् श्वः महाशिवरात्रि पर्वदिन शुभ संदर्भे सर्वेभ्यो शुभाशयाः धन्यवादाः शुभाशयाः धन्यवादाः
धन्यवादः महोदय। धन्यवादः महोदय। धन्यवादः। केशव धन्यवादः केशव महोदय। महोदय भवतः शिवरात्रे कार्यक्रमं किम्? मम पृच्छन्तु वा महोदय? अस्तु। आम् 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 अत्र विशेषकार्याणि नास्ति। सामान्य पूजा, सामान्य दैवदर्शनं, देवालयदर्शनं, दैवस्मरणं, ग्रन्थपठनं, उपवासं, शुगर् अस्ति, ब्लड् शुगर् अधिकतः रात्रि उपाहारं खादामि, रात्रि पर्यन्तं उपवासं शक्नोमि चेत् जागरणम् इति मम कार्याणि। जागरणं कथं? उत्तमं। कति घण्टाः पर्यन्तं? रात्रि 8 9 पर्यन्तं। सूर्योदयपर्यन्तं? सूर्योदयतः अद्य रात्रितः श्वः रात्रि पर्यन्तम् उपवासं। फलं खादामि, चायं पिबामि, शुगर् टेब्लेट्स् स्वीकरोमि। सो अतः आवश्यकम्। पानं फलं खादम् आवश्यकम्। धन्यवादः महोदय। नमस्कारः। धन्यवादः महोदय। अहं संजीव रेड्डी। नमस्कारः महोदय। नमस्कारः महोदय। नमस्कारः महोदय। सो अहं शिवरात्रि दिनं जागरणं न कर्तुम्। आरोग्यं सम्यक् नास्ति खलु? म आरोग्यं सम्यक् अस्ति वा? सम्यक् महोदय? अस्ति। डायबिटिक्। अस्तु अस्तु। उपवासं not advisable. What we say? Not advisable. न करणीयं। न करणीयम् इति वैद्यः उक्तवान्। वैद्य उक्तवान्। न सूचनीयम्। अहम् उपवासं जागरणम् अपि कर्तुं न शक्नोमि। मम स्वास्थ्यः अपि सम्यक् नास्ति। अहं दवा अधिकानि स्वीकरोमि, अतः उपवासः नास्ति। नामस्मरणमपि? नामस्मरणं, उत्तमं खलु? कोविल देवालयं गच्छामि। भगवद्गीता। नमस्ते महोदय। नमस्ते। नमस्ते महोदय। पावनी महोदय वा? नमस्ते। नमस्कारः। संजीव रेड्डी महोदय, जागरण अर्थ निद्रा नास्ति। जागरण अर्थ भवान् अहं ब्रह्मास्मि अर्ध ध्यान करोमि। प्रवीण महोदय, तव देशानि शिवमन्दिरम् अस्ति वा? शिवदेवालयम् अस्ति वा? शिवदेवालयं नास्ति। श्रीकृष्ण देवालयम् अस्ति। वैष्णवालयम्। शैत्यं कुत्र
कुत्र अस्ति तव देशे तस्य देशे शैत्यम् अपि मैनस् अद्य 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 -5 डिग्रीस् उष्णोग्रता अस्ति सेल्सियस् प्रातःकाले प्रातःकाले रात्रिसमये इतोपि रात्रि समये अधिकं किञ्च पादोन न? किञ्चित् स्वल्पम् अस्ति हा। महोदय तव देशं नाम किम्? मम देशं नाम फिन्लाण्ड् आम् नमस्कारं महोदय। नमस्कारः महोदय नमस्कारः महोदय। सर्वेभ्यो नमस्कारः। नमस्कारं महोदय। नमस्कारं महोदय। अहं जानामि। धन्यवादः। इन्द्रादेवी महोदये, भवती किं नगरं निवासति? मम नगरं भाग्यनगरे। आम् మ్యూట్ లో ఉన్నాను. शारदा महोदये, भवती अल्पाहारं खादति वा? आम्। शारदा महोदये, श्वः उत्सवार्थं किं करिष्यति भवती? वयं सर्वामः पश्यन्ति एव। अहमपि समयम् अस्ति चेत् दूरवाण्यां पश्यामि अवश्यं। नो चेत् महोदय तव नाम किम्? महोदय, तव नामं किम्? मम नाम विजयरामलक्ष्मीः। विजयरामलक्ष्मी महोदय, तव गृहं काकिनाडस्य कुत्र अस्ति? काकिनाडायां देवालय स्ट्रीट् वीथि। अहं काकिनाड नगरस्य जननं कृत्वा मम विवाह, मम पुत्र, मम विद्या संस्थायां काकिनाडायाम् अस्ति। उत्तमं महोदय। उत्तमम्। सर्वं काकिनाडे। अस्तु, सर्वेभ्यो नमस्कारः। समयः जातः, अस्माकं शिबिरस्य आरम्भं कुर्मः। प्रप्रथमम् अहं मम प्रार्थनां करिष्यामि। तदनन्तरं
कृपया ध्येयमन्त्रं गायामः। अस्तु। ॐ